आयुष्यसूक्तम् ओम् यो ब्रह्मा ब्रह्मण उज्जहार प्राणेश्वरः कृत्तिवासाः पिनाकी ईशानो देवः स न आयुर्दधातु तस्मै युहोमिह विशाकृतेन विभ्राजमानः शरीरस्य मध्याद्रोचमानो घर्मरुचिर्यागात् समृत्युपाशानपनुज्य घोरारिहायुषेण घृतमत्तु देवः ब्रह्म ज्योतिर्ब्रह्मपत्नेषु गर्भम् यमादधात्पुरुरूपम् जयन्तम् सुवर्णरम्भग्रहमर्कमर्चन्तमायुषे वर्धयामो घृतेन श्रियन्लक्ष्मीमौपलामम्बिकाङ्गाम् षष्ठीम् जयामिन्द्रसेनेत्युदाहुः ताम् विद्याम् ब्रह्मयोनिपुंसरूपामिहायुषे तर्पयामो घृतेन दाक्षायण्यः सर्वयोन्यः सुयोन्यः सहस्रजो विश्वरूपाभिरूपाः ससूनवः सपतयः सयोध्या आयुषेण घृतमिदम् जुषन्ताम् दिव्यागणा बहुरूपाः पुराणायुष्ठिलो नः प्रमध्वम् दुरीयान् तेभ्यो जुहोमि बहुधा कृतेन प्रजागुण्डीरिषो मोत वीरान् एकः पुरस्ताद्य इदम् बभूव यतो बभूवुर्भुवनस्य गोपाः यमप्येति भुवनगुंसाम् पराये स नो हविर्घृतमिहायुषेत्तु देवः वसून् रुद्राणादित्यान् मरुतोधसाध्यान् रुभोन् यक्षान् गन्धर्वागुश्च विरोगश्च विश्वान् भृगून् सर्पागुश्चाङ्गिरसोऽध सर्वान् घृतगुम् हुत्वा स्वायुष्यमिहयामशश्वतो विष्णो त्वन्नो अन्तमश्चर्म यच्छसहम् च प्रतेधारामधुश्च्युत उत्सन्दुह्रते अक्षितम् ॐ शान्तिः शान्तिः शान्तिः।